मित्रयान आपो पदयः सन्तो दुर्मित्रया स्वस्ति सन्तो देवस्मान्येषु यज्ञवैनिकं तत्तत्सुरदेवहितमस्ता सुप्रमत्तरः वश्येम सरदः सतं देवेन सरदः सतोभिष्णुयां सतं ब्रह्मवाम सरदः सतमदीनाः श्याम सरदः सतं भो यश सरदः स्वपाक हरे ओम हरि ओम स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु अयं वयः पृथिव्यामयो कलिको मयो दिव्यन्तरिक्षे वयोधा सरस्वतीः प्रतिष्ठा सन्तु मह्यम् ॐ विष्णोर्धातमसि विष्णोस्तस्य विष्णो विष्णोर्षोडश विष्णो भवत् वैष्णवमसि विष्णुमेतो ॐ अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसो देवता रुद्रो देवता विद्यो देवता मरुतो देवता विश्वै देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता सत्यो जातं प्रपद्यामि सत्यो जाताय वै नमो नमः भवे भवेनाति भवस्तमभवद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय बलमोहनाय नमो सर्वभूतगमनाय नमो मनोन्मनाय नमः अघोरेभ्यः घोरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते रुद्ररूपेभ्यः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानो सर्वविद्यानां सर्वभूतानां ब्रह्मादेव ब्रह्मणो देवब्रह्मा सुधा ब्रह्मा ब्रह्मा शिवो कृष्ण सदा शिवो ओम शिवो नामासि स्वदिष्टे विता नमस्ते अस्तु मामाहि गुंते निवर्तयाम्यायोक्ते नाद्याय प्रजननाय सोगाय सूर्यास्ताय सूर्याय ओम विश्वानि देव समित दुरितानि परा जगद्वन्दना सुभावोऽन्योः शान्तिरन्तरिक्षगुं प्रभवे शान्तिरामः शान्तिरोपदयः शान्तिः वनस्पतयः शान्तिर्दैवेव शान्तिर्ब्रह्म शान्तिः सर्वगुण शान्तिः शान्तिरेव शान्तिः शान्तिः ॐ सर्वेषां वाये भवेदानां भूतसो यस्साम सर्वेषामेवैव वेदवेदानां गुणसेनानि चिन्तदेवो शान्तिः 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 ॐ ब्रह्ममुरारिसुरातिदलिङ्गं निर्मलवासुदशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवमुनिब्रह्मराजलिङ्गं कामदहं करुणाकरलिङ्गं रावणदर्पविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं सर्वसुगन्धिसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कनकमहामणिभूषितलिङ्गं गणपतिवेष्टितशोभितलिङ्गं दक्षसुयज्ञविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारसुशोभितलिङ्गं सञ्चितपापविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवगणार्चितसेवितलिङ्गं मावैर्भक्तिविरेवचलिङ्गं दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् अष्टधनोपरिवेष्टितलिङ्गं सर्वसमुद्भवकारणलिङ्गम् अष्टदरिद्रविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं सुरगुरुसुरवरभूषितलिङ्गं सुरवनपुष्पसदार्चितलिङ्गं परात्परं परमात्मकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् ॐ नमः शिवाय।